नवनीत भवानेव प्रथमं श्लोकं वदति वा? आं महोदय। पठामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। सम्यक्। तर्हि वयम् अग्रे सरामः। तत्र गतसप्ताहे यदा मिलितवन्तः, गतसप्ताहे अहम् आसं वा न स्मरामि इदानीम्। आगतवान् वा? आं महोदय। अस्तु, तर्हि गतसप्ताहे अपि अहं किञ्चित् कालमेव आगतवान् वा न स्मरामि इदानीं। कुत्र प्रश्न अस्ति? क्रियापदानि रूपाणि उपयोग कदा एंड कुत्र। मम ध्वनिः श्रूयते वा? आम् महोदय। अस्तु, तो तर्हि कुत्र इति प्रश्नः अभवत् वा? तद् इत्युक्ते वयम् इदानीं किं कुर्वन्तः स्मः इत्युक्ते अभ्यासपुस्तके प्रतिविभागम् इत्युक्ते प्रतिपाठं तत्र पुनः परिशील्य ततः प्रश्नान् वयं लिखामः, अनन्तरम् उत्तराणि वदामः। सः एकः अंशः। अनन्तरं सामान्य तत्र सामान्यरीत्या तत्र अन्ये प्रश्नाः भवन्ति वा अथवा सन्देहः अस्ति वा, तत्र समाधानं किम् इति तदेव किल इदानीं कुर्वन्तः स्मः। आम् आम् अस्तु, तर्हि तत्र गतसप्ताहे यदा वयं मिलितवन्तः कुत्र इति किल, इदानीं स्मरामि इदानीं तत्र किं वयं क्रियापदानां 5.1 कृतवन्तः वा? ओ कुत्र, कुत्र अस्ति इति। अस्तु अस्तु, सो प्रायः भवन्तः प्रश्नान् लिखितवन्तः, उत्तराणि अपि उक्तवन्तः इति स्मरामि। अस्तु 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 अस्तु, तर्हि इदानीं किं कुर्मः, तत्र कदा इति प्रश्नः तत्र अद्यापि मया किञ्चित् शीघ्रमेव गन्तव्यमस्ति। 6:30 अन्यत् एकं मेलनम् अस्ति, तत्र गन्तव्यं। कदा इति प्रश्नः, तत्र किं, कुत्र, कति, अनन्तरं कदा इति। किम् इति भवति तत्र वस्तुनिर्देशः इति तत्र उत्तररूपेण आगच्छति। वस्तुनिर्देशः इत्युक्ते उदाहरणं तत् किम्, एतत् किम्, सः कः, एषः कः, सा का, एषा का, तथा प्रश्नः भवति। तत्र उत्तररूपेण तु तत् किम् इति यदा पृच्छामः, तद् वस्तु भवतु अथवा यत् किमपि भवतु, तत् किम् इति, तत्र किमपि वस्तु अस्ति, तस्य वस्तुनः निर्देशः तदेव उत्तररूपेण आगच्छति। तथैव सः कः इति पृच्छामः, कश्चित् पुरुषः रामः इति तस्य नाम, सः रामः इति वदामः। अथवा सा का, सा सीता इति वदामः। तथा तर्हि तत्र वस्तु इत्युक्ते अचेतनवस्तु यत्किमपि भवतु भवति, सामान्यतया वयं तत् किम् एतत् किम् इत्येव पृच्छामः। उदाहरणं घटी अस्ति, घटी तु स्त्रीलिङ्गपदं जानीमः। सा का अपि प्रष्टुं शक्नुमः, चिन्ता नास्ति। उत्तरं तु सा घटी इति उत्तरम् आगच्छति। परन्तु सामान्यतया अचेतनवस्तु इत्युक्ते पुरुषः अथवा बालकः, महिला अथवा बालिका भवति, तदा एव सः कः, सा का इति पृच्छामः। अन्यथा यत् इत्युक्ते अचेतनवस्तु यत्किमपि भवतु, तत्र वयं सामान्यतया तत् किम् एतत् किम् इति पृच्छामः। अस्माकं
तत् घटी वक्तुं शक्नुमः? न तत् न सा- न शक्यते, न न न तत् किम् इति प्रष्टुं शक्नुमः। किमर्थम् इत्युक्ते तत् इति नपुंसकलिङ्गे अस्ति, किम् इति नपुंसकलिङ्गे अस्ति, तत्र तद् गच्छति, तत् किम् इति। अनन्तरं घटी इति वस्तु अचेतन वस्तु अस्ति, तदर्थमेव तत् किमिति प्रश्नः साधु। उत्तरं तु सा घटी अथवा एषा घटी एव। उत्तर किमर्थं घटी इति स्त्रीलिङ्गे अस्ति, तत् घटी न भवति किल, तत् इति नपुंसकलिङ्गे अभवत्, न गच्छति तत्। अस्तु तत्र पदद्वयं यदस्ति, घटी इति स्त्रीलिङ्गे भवति पदं, तत्र स्त्रीलिङ्गवाचक तत्र किं वदामः, सा घटी तत् सूचकपदमेव, इत्युक्ते तद् इति यद् यः शब्दः स्त्रीलिङ्गे एव तत् पदं भवेत्, तन्नाम सा घटी, एषा घटी इत्येव भवेत्, तत् घटी इति न भवति। एतद् वक्तुं शक्नुमः किञ्चित्, तत् वस्तु घटी घटी इति तथा वक्तुं शक्नुमः, परन्तु तत्र किं भवति, वस्तु इति नपुंसकलिङ्गे अभवत्, तत् इति नपुंसकलिङ्गे अभवत्, अस्तु वा। परन्तु केवलं किं वदामि, उदाहरणरूपेण उक्तवान्, तथा कदापि न वदामः, सा घटी एषा घटी इत्येव वदामः। अवगतम्? अवगतं महोदय। अस्तु, तर्हि सो किम् इति भवति, किम् इत्युक्ते कः का अपि तत्र अस्ति इति अर्थः, तत्र वस्तुनिर्देशः इति। कुत्र इति भवति, स्थाननिर्देशः, स्थानं निर्दिशति तद्, तेन किमपि स्थानम्, अत्र उदाहरणं सामान्यम् उत्तरं भवति, तत्र अस्ति, अत्र अस्ति, अन्यत्र अस्ति, सर्वत्र अस्ति इति। तत्र सामान्यम् उत्तरं। तानि पदानि अपि, अत्र, तत्र, अन्यत्र अथवा कुत्र इति प्रश्नः, सर्वत्र इति अपि उत्तरम्, एतानि सर्वाणि पदानि तत्र अन्ते त्र इति अस्ति किल, त्र, तेन एवम् अवगच्छामः तद् स्थानं सूचयति इति, तानि पदानि स्थानं सूचयन्ति। अस्तु, कुत्र इति प्रश्नः भवतु, सर्वदा स्थानमेव उत्तररूपेण तत्र भवति, अस्तु वा। सामान्य उत्तरं नाम अत्र, तत्र, अन्यत्र, सर्वत्र इति। पुनः कुत्र इति प्रश्नः भवति, वयं इदानीमेव गतसप्ताहे पठितवन्तः, तत्र तु एकं निश्चितं स्थानं, तत् स्थानं तत्र वयं उत्तररूपेण सूचयामः। उदाहरणं, नवदेहली नगरं भारतदेशः, नवदेहली नगरं कुत्र अस्ति, भारतदेशे अस्ति। पूर्णवाक्यं, नवदेहली नवदेहली नगरं भारतदेशे अस्ति। अस्ति। नवदेहली नगरमिति एकमेव पदं, यदा एकमेव पदं भवति एवं न वदामः, नवदेहली नगरं, तथा न वदामः, नवदेहली नगरं, तत्र विना श्वासस्य त्यागेन तद् वदामः, अस्तु वा। नवदेहली नगरम् इति एकमेव पदं, तथैव भारतदेशे एकमेव पदं, तत्र भारतदेशः इति स्थानं, तदपि निश्चितं स्थानं, तद् रष्यादेशे नास्ति, चन्द्रलोके नास्ति, अथवा अत्र तत्र वयम् अन्यत्र इति न वदामः, भारतदेशे इति वदामः, तत्रापि कुत्र इति प्रश्नः, अस्तु वा। तत्र रामः इति भवति, उदाहरणं भारतदेशः रामः इव, तत्र रामः रामे, तथा भारतदेशः भारतदेशे। अनन्तरं सीता इति भवति सीतायां, तथा उदाहरणं गङ्गा, पवित्रजलम् अस्ति, पवित्रजलं कुत्र अस्ति, पवित्रजलं गङ्गायाम् अस्ति, गङ्गायाम् अस्ति, तत्र। तथैव जानकी जानक्यां,
नदी नद्यां, घटी घट्यां। सूची अस्ति, सूची कुत्र अस्ति? अत्र सूची अस्ति, अत्र सूची अस्ति, सूची कुत्र अस्ति? सूची घटी, सूची कुत्र अस्ति? घट्याम् अस्ति। पूर्णवाक्यं। सूची घट्याम् अस्ति। सूची घट्याम् अस्ति, घट्याम् अस्ति, अस्तु वा? तथैव तत्र किं वदामः? श्वेतभवनं, वाशिङ्ग्टन् DC नगरं। श्वेतभवनं कुत्र अस्ति? श्वेतभवनं वाशिङ्ग्टन् DC नगरे अस्ति, तथा, अस्तु वा? तत्र तद् कुत्र इति प्रश्नः। अनन्तरं कति इति प्रश्नः। कुत्र इति प्रश्नः स्थाननिर्देशः उत्तररूपेण आगच्छति। कति इति प्रश्नः तत्र संख्या निर्देशः, संख्या एव उत्तररूपेण तत्र भवति। उदाहरणं संस्कृतवर्गः, संस्कृतवर्गे कति जनाः सन्ति? संस्कृतवर्गे 5 जनाः संस्कृतवर्गे 5 जनाः सन्ति। गोविन्दः शिक्षकः, नवनीतः अपि शिक्षकः। संस्कृतवर्गे कति शिक्षकाः सन्ति? संस्कृतवर्गे 2 शिक्षकद्वयम् द्वयम् अस्ति, द्वयम् इति योजयामः, अस्तु वा? शिक्षकद्वयम् अस्ति, अस्तु वा? तत्र महिलाः 3 सन्ति। तत्र कति महिलाः सन्ति? महिलात्रयम् महिलात्रयम् अस्ति, सन्ति न? अस्ति, महिलात्रयम् अस्ति, अथवा 3 महिलाः सन्ति, तथा। तो महिलात्रयम् इति भवति चेत् तत्र गणः भवति। तिसॄणां महिलानाम् एकः एव गणः, तदर्थमेव महिलात्रयम् अस्ति इति एकवचने भवति। 3 महिलाः सन्ति इति 3 महिलाः इति तत्र बहुवचने भवति। अवगतम्? तथा तत्र शिक्षकद्वयं महिलात्रयम् एकमेव पदं वा? सत्यं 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 सत्यं। तत्र एकमेव पदं न भवति, तत्र किं भवति? शिक्षकद्वयम् अस्ति, तत्र अर्थः न भवति। किमर्थम् इत्युक्ते शिक्षक इति तत्र शब्दः अस्ति किल, तत्र तस्य सम्बन्धः कथं वाक्ये, तदर्थमेव शिक्षकद्वयम् इति एकमेव पदम्, अनन्तरम् अस्ति इति तत्र भवति। अनन्तरं एकक्षणम् एतत् दूरवाणी स्वीकरणीयं, कृपया अग्रे नयतु किञ्चित्। भवतां प्रश्नः अस्ति वा? कस्यचित् प्रश्नः? नवनीत महोदय, 3 महिलाः सन्ति, द्वयं महिलात्रयम् अस्ति। that is also something or वेलात्रयम् अस्ति। यदा महिलात्रयम् अस्ति संयोज्य वदामः तदा अस्ति इति भवति। द्वयम् अस्ति, त्रयम् अस्ति, चतुष्टयम् अस्ति, पञ्चकम् अस्ति, सर्वत्र अस्ति इत्येव क्रियापदम्। यतोहि एकवचने वयं गणयामः, परन्तु यदा भिन्न शब्दत्वेन वदामः, यथा 3 महिलाः, तत्र शब्दद्वयम् अस्ति, तत्र भिन्न शब्दाः सन्ति, तत्र वचनं वयं पश्यामः, तदा 3 महिला, 3 इत्युक्ते बहुवचनम्, अतः तत्र 3 महिलाः सन्ति। 4 4 बालकाः सन्ति। आम्,
चतुष्टयं बालकचतुष्टयम् अस्ति. आम् So that becomes a पञ्चबालकाः singular word. हा यदा चतुष्टयं त्रयं द्वयम् इति वयं वदामः तदा एकवचने Ah, हा asti, अस्ति आम् asti. But So, if you द्वे put the chatur बालकाः सन्ति न santi, शुद्धम्. न तत्र द्विवचनमस्ति द्वौ बालकौ स्तः इति भवति द्विवचनं द्विवचनं. भिन्नमस्ति वी हेवन्ट लर्न्ड द्विवचनं अतः यदा द्विशब्दस्य उपयोगं कुर्मः तदा बालकद्वयम् अस्ति इत्येव वयं वदामः सुलभं भवति द्विवचनं मास्तु अधुना So, तिस्र बालिकाः अस्ति I mean सन्ति बालिकात्रयम् अस्ति. हा एकः प्रश्नः अस्ति महोदय आम् केन किञ्चित् किञ्चन and just now you asked a question I forget like that all those were kutra santi I mean how do we learn those तत्र किं शब्दस्य रूपाणि तत्र यदि पुल्लिङ्गे अस्ति तदा कथं भवति कः इति भवति किल पुल्लिङ्गे कः तत्र चित् इति योजयामः अन्ते कः प्लस् चित् कश्चित् oh कश्चित् कः बहुवचने कथं भवति के इति भवति किल बहुवचने के इति भवति तदा के प्लस् चित् केचित् तथैव तृतीयाविभक्तौ केन इति भवति केनचित् एवं योजयामः परन्तु अभ्यासपुस्तके नास्ति इति मन्ये चित् चन नास्ति. यद्यपि यद्यपि अहं पठितुम् इच्छामि कुत्र how I mean कथं यदि भवती तद्विषये पठितुम् इच्छति कुत्र इति पृच्छति वा तत्र अहं यत्र पठितवान् इति वदामि प्रवेशः इति पुस्तकमस्ति प्रवेशः DLP पुस्तकमस्ति डिस्टेन्स् लर्निङ्ग् प्रोग्राम् मध्ये प्रवेशः इति पुस्तकमस्ति तस्मिन् पुस्तके अस्ति एतद्विषयः एषः विषयः नवनीत् महोदय गतसप्ताहे वयं पठितवन्तः प्रेषयतु आह्वयतु क्रियापदानि उपयुज्य वाक्यानि वदतु नवीन् महोदय कृपया अधुना अहं भोजनं करोमि इति चिन्तयतु तदा अहं वदामि कृपया प्रेषयतु यः कोऽपि परिवेषयति अथवा प्रेषयतु परिवेषयतु अहं भिन्नम् उक्तवान् प्रेषयतु अहं पत्रं प्रेषयामि मम मित्राय पत्रं प्रेषयामि गोविन्दमहोदय उक्तवान् गृहं प्रति पत्र प्रेषयति प्रति गृहं प्रति प्रति तत्र तद् उद्दिश्य गृहम् उद्दिश्य पत्रं प्रेषयतु गृहं पत्रं प्रेषयतु इति तत्र सन्देहः भवति तदा वयं स्पष्टीकरणार्थं गृहं प्रति प्रेषयतु इति वयं वदामः टुवर्ड्स् द होम् टु द होम् एवं रामं प्रति प्रेषयति रामं प्रति प्रेषयतु तम् उद्दिश्य प्रेषयतु महोदय कदा निद्रां करोति शुद्धम् अशुद्धम् कदा निद्रां करोति सम्यक् ओके सः कदा गच्छति सम्यक् ओके
सः पाठशाला कदा पाठशालां गच्छति इति स्यात्। पाठशालां गच्छति। भगिनी आह्वयति सः व्यायामं करोति। अहम् आह्वयति आह्वयति अहं शीला प्रति आह्वयति शीलाम् आह्वयामि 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 शीलाम् आह्वयामि प्रति इति न भवति तत्र। ओके शीलां प्रति प्रेषयामि। शीलां प्रति हा। प्रेषयामि प्रेषयामि इत्युक्ते मीनिंग नो नीड् फॉर प्रति क्वेश्चन हा प्रेषयामि प्रेषयामि इत्युक्ते सेण्ड्। सेण्ड् आह्वयति यदा आह्वयति इति वदति तदा प्रति इति न वदामः। न वदामः हा। सो प्रति इत्युक्ते ऐ मीन् प्रति कदा हा यदा वयं कुत्र उपयुज्य करणीयं तत्र शीलां प्रति आह्वानं प्रेषयति शीलां प्रति आह्वानं ददामि आह्वानं प्रेषयामि एवं आह्वानं ददामि ओके प्रति इत्यस्य टुवर्ड्स् इति चिन्तयतु तदा किञ्चित् स्पष्टं भवति। महोदय that प्रश्न सर्वनामपदम् is it किं कुत्र no प्रश्नवाचकपदं पदानि सप्तककाराः किं महोदय किं कुत्र किं कुत्र कदा कति तत्र न तत्र आर्डर् मध्ये एव वदतु यतोहि तत्र कण्ठस्थीकरणाय उपयोगः कदा किं कुत्र कति कुतः कदा किं कुत्र कति कदा किं कुत्र कति कदा कुतः कथं किमर्थं कुतः कथं किमर्थं कुतः कथं किमर्थं कथं किमर्थं कुतः कुत्र कति कदा कुतः कथं किमर्थं किं कुत्र कति कदा कुतः कथं किमर्थं तो कः का तत्सर्वं किं मध्ये अस्ति। ओ किम् इति नपुंसकलिङ्गपदं किल पुल्लिङ्गे कः इति भवति स्त्रीलिङ्गे का इति भवति तदेव पदं। अपेक्षया इत्यस्य प्रयोगं जानन्ति वा अपेक्षया वयं गतवासरे वर्गे वयं कुर्मः नाट् कुर्मः कृतवन्तः आम् अभ्यासं कृतवन्तः महोदय। तर्हि कस्मिन् विषये अभ्यासः आवश्यकः इति चिन्तयति अधुना कस्मिन् विषये अभ्यासम् इच्छति सर्वं वा Like तर्हि numbers and also what is it सम्बन्धः तर्हि यदा कदा मातुलाः ओ एवं and तर्हि what is it what is the word for number संख्यापदानि तर्हि एकवारं संख्याः वदामः
एकतः 20पर्यन्तं वदन्तु प्रथमं। महोदय परीक्षायाम् I mean or कुत्र what is the word यत्र oh no यत्र कुत्रापि यत्र कुत्रापि लेखनीयं संख्या नंबर लिखामः या the word इत्युक्ते प्रायः शब्दः भवति। शब्दः प्रायः शब्दः भवति। संख्या नंबर लेखनीयम् इति मम अनुभवे नास्ति, परन्तु भवतां परीक्षा भिन्ना अस्ति। अहं तु तत् एतां परीक्षां न कृतवान्। आम्। Not कृतवा? You have not taken नवनीत exam? महोदय न। भाषा नवनीत महोदय went directly to कृतवान्। किम् उक्तवती भाषा वाल्मीकि प्रवेश परीक्षायाः कृतवान् कः किल नवनीत? अहं प्रश्नं न अवगतवान्। Did you do like Bhasa, Valmiki, Pravesha, that kind of exams? भाषा वाल्मीकि परीक्षा इति अस्ति वा? अहं न जानामि। अहं केवलं संस्कृतभारत्याः I परीक्षा। saw it in the this thing registration site. ताः तु नूतनपरीक्षाः स्युः। मम यदा अहं पठामि स्म तदा ताः न स्युः। अहं केवलं DLP परीक्षाः कृतवान्। तत्र प्रवेशः, परिचयः, शिक्षा, कोविदः, परीक्षा चतुष्टयमस्ति तत्र। तर्हि संख्याः वदामः एकवारम्। 1 2 3 4 5 6 7 षट् सप्त 8 9 10 11 12 एकादश द्वादश त्रयोदश चतुर्दश पंचदश षष्टदश Is it पंचादश or पंचदश? षोडश सप्तदश अष्टादश नवदश विंशतिः अष्टादश नवदश विंशतिः। अप्येकवारम् 1 तः 20 पर्यन्तम्। ओके 1 2 3 4 5 6 7 8 9 10 एकादश द्वादश त्रयोदश चतुर्दश पंचदश षोडश सप्तदश अष्टादश नवदश विंशतिः। उत्तमम्। अधुना 20 तः 40 पर्यन्तम्। एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत्। शिलामहोदय तत्र अदृष्ट्वा वदामः। ओके एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत्। अनन्तरं कोऽपि एकत्रिंशत् द्वित्रिंशत् तत्र त्रित्रिंशत् त्रयस्त्रिंशत् किञ्चित् भिन्नं भवति। चतुर्त्रिंशत् चतुस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत्
त्रिंशत् षट् षट् षड् इति न भवति, षट् त्रिंशत्। षट् त्रिंशत् हा सप्तत्रिंशत् सप्त अष्टात्रिंशत् हा नवत्रिंशत् and चत्वारिंशतिः। हा अत्र अप्येकः अस्ति, हा 40 इत्येव, तत्र 32 इति नास्ति, 32। द्वात्रिंशत् अप्येकवारं 20 तः 40 पर्यन्तम् एकत्रिंशत् मया गन्तव्यं, हा क्षम्यतां, तत्र फोन् काल् अपि आगतं, क्षम्यताम्। अनन्तरं इदानीं तत्र मेलम् अस्ति इति उक्तवान् किल, तत्र गच्छामि। तर्हि नवनीतः तु अस्ति, प्रश्नः अस्ति चेत् यथा सः इदानीं कुर्वन् अस्ति एव, कृपया कुर्वन्तु। अनन्तरम् अग्रे यथा अहं पूर्वं सूचितवान् आसम्, तत्र सेक्षन् 6 मध्ये तु तत्र शिष्टाचारपदानि सन्ति, हरि ओं, सुप्रभातं, स्वागतम् इत्यादीनि पदानि। तत्र 7 मध्ये पुनः कुत्र गच्छति इति प्रश्नः तत्र। तो तत्र किं भवति, क्रियापदकोष्ठके क्रियापदानि सन्ति किल, पठति, क्रीडति इत्यादिकं। तो तत्र किमपि पदं भवतु, कुत्र अस्ति, कुत्र भवति, कुत्र पठति इत्यादिकं, सर्वत्र उत्तररूपेण रामः रामे, सीता सीतायां, जानकी जानक्यां, वाहनं वाहने तथैव भवति। केवलं 4 क्रियापदानि, गच्छति, आगच्छति, नयति, आनयति, 4 क्रियापदानि। तत्र तु उत्तरं किञ्चित् भिन्नप्रकारेण भवति। कुत्र गच्छति तत्र तु रामः रामं तथा भवति रूपम्। उदाहरणं कार्यालयं, नवनीतः गच्छति, नवनीतः कुत्र गच्छति, नवनीतः कार्यालयं गच्छति। अथवा सीता सीताम्, उदाहरणं तत्र पाठशाला, बालकः गच्छति, बालकः कुत्र गच्छति, बालकः पाठशालां गच्छति। तथैव जानकी जानकी, काशी काशीं, पुरुषः गच्छति, पुरुषः कुत्र गच्छति, पुरुषः काशीं गच्छति। मन्दिरं, अर्चकः अर्चकः कुत्र गच्छति, अर्चकः मन्दिरं मन्दिरमेव मन्दिरं गच्छति। सो गच्छति, आगच्छति, नयति अपि तथैव, आनयति अपि। अत्र तु इति उत्तरं भवति। सो इतोपि क्रियापदद्वयम् अस्ति क्रियापदकोष्ठके, पेज् 5 and 6। तत्र प्रेषयति इति एकं क्रियापदम्, आह्वयति इति द्वितीयं क्रियापदं। तत्र किं भवति, तत्र यथा गच्छति, आगच्छति, नयति, आनयति, तत्रापि एव भवति, परन्तु वयं किं कुर्मः, तत्र इतोपि एकं पदं तत्र योजयामः, प्रति इति योजयामः। उदाहरणं नवनीतः प्रेषयति, नवनीतः तत्र पत्रं प्रेषयति, नवनीतः पत्रं कुत्र प्रेषयति इति प्रश्नः। नवनीतः पत्रं भारतं प्रति प्रेषयति, तथा भवति। अस्तु वा? तत्र कृपया तद् चिन्तयन्तु, तदनुगुणं भवन्तः अभ्यासं कुर्वन्तु। सो इदानीं किं कुर्वन्तु, तत्र सेक्षन् 7 इत्युक्ते तत्र 7.1 7.2 अस्ति। अनन्तरं सेक्षन् 8, सेक्षन् 8 मध्ये तु तत्र किं भवति, तत्रापि कुत्र इत्येव प्रश्नः। उत्तरं तु पुरतः अस्ति, पृष्ठतः अस्ति, वामतः अस्ति इति भवति। तत्र अस्तु वा? तद् कुर्वन्तु। तत्र 8 मध्ये अस्ति भवति। अनन्तरं सो 8 कुर्वन्तु, 7 and 8 कुर्वन्तु। अनन्तरं वयम् अन्तः बहिः अनन्तरं पश्यामः। अस्तु वा? तर्हि नवनीतः अग्रे नयति। महोदय, एकः प्रश्नः, तत्र आह्वयति इत्यस्मिन् अपि प्रति इति वदामः वा, केवलं प्रेषयति? तत्र किम् अस्ति, उदाहरणं
इदानीं गोविन्द आह्वयति, गोविन्दः कम् आह्वयति, गोविन्दः नवनीतम् आह्वयति, तत्र कं नवनीतम् आह्वयति इति। आम् परन्तु गोविन्दः नवनीतं कुत्र आह्वयति? सो गोविन्दः नवनीतं कश्चित् उत्सवं प्रति आह्वयति, तथा वदामः। अस्तु अस्तु सो उत्सवे आह्वयति प्रायः सम्यक् न भवति इति चिन्तयामि। उत्सवं प्रति आह्वयति प्रायः सम्यक् भवेत् इति। आम् अस्तु। अस्तु। सो एक्चुअली त्रिधा सर्वाणि क्रियापदानि माइनस गच्छति, आगच्छति, नयति, आनयति, प्रेषयति, आह्वयति। प्रथमा तत्र तु रामः रामे तथा भवति। गच्छति, आगच्छति, नयति, आनयति, तत्र केवलं इत्येव, रामं, सीतां, जानकीं, वाहनमिति। प्रेषयति, आह्वयति, तत्र प्रति इति एकं पदं तत्र योजयामः। अस्तु वा? अहम् इदानीं नवनीतं पोस्ट् कृत्वा गच्छामि, कारयित्वा गच्छामि। क्षम्यतां, तत्र इदानीं तदेव किमर्थं तत्र कर्तुं न शक्नोमि इति। अहं तत्र पार्टिसिपेण्ट्स् तत्र ऐकान् करणीयमासीत् मया। अहं पुनः पुनः शेर् कुर्वन् अस्मि। किमर्थं शेर् आगच्छति इदानीम् अवगतम्। अस्तु, मेक् होस्ट्। अस्तु, मिलामः। शुभम्। अस्तु, मिलामः। धन्यवादः। धन्यवादः। धन्यवादः महोदय। अस्तु, तर्हि किं कुर्मः? यथा गोविन्द महोदय उक्तवान् तथा क्रियापदकोष्ठकं पश्यामः। तत्र प्रथमक्रियापदमस्ति, अथवा सर्वाण्यपि दृष्ट्वा एकैकं वाक्यं वदामः, अथवा अहमेव प्रश्नं पृच्छामि, भवन्तः वाक्यं वदन्तु। पठति इति प्रथमक्रियापदमस्ति। बालकः कुत्र पठति? बालकः पाठशालायां पठति। उत्तमं। बालकः किं पठति? बालकः पुस्तकं पठति। उत्तमं। बालकः कथं पठति? बालकः सम्यक् ज्ञानार्थं पठति। सम्यक् पठति। सम्यक् पठति। ओ, बालकः किमर्थं पठति। पठति? उच्चैः पठति अथवा किमर्थं पठति? ज्ञानार्जनार्थं पठति। ज्ञानार्जनार्थं, बालकः ज्ञानार्थं पुस्तकं पठति। ज्ञानार्थं पठति। उत्तमं। किं, कुत्र, कति, कदा? कदा पठति? बालकः सायंकाले प्रातःकाले 6:00 पठति। उत्तमं। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थं? कुतः इति तत्र न युज्यते, अतः अग्रिमं पश्यामः। क्रीडति। बालकः कुत्र क्रीडति? बालकः क्रीडाङ्गणे उत्तमं। बालकः और किम्? उद्याने उद्याने क्रीडति। गृहे और वने वने क्रीडति। वने। बालकः तत्र नदी इति उपयुज्य वदतु वाक्यं। बालकः नद्यां क्रीडति। नद्यां क्रीडति। क्रीडति। What is the word? नद्यां तरति। क्रीडति in the तरति। नद्यां तरति। तरति स्विमिंग। आम्। प्रश्नः आसीत् वा शीला महोदय? बालकः नद्यां स्नानं महोदय तरति। स्नानं करोति। आम्। नद्यां बोट राइड, व्हाट डू यू से? नद्यां नौकाविहारं करोति। आम्। नौकाविहारं करोति। बालकः अथवा बालकः मास्तु, अम्बा कं निन्दति? रात्रे 9:10 कं निन्दति? गृहे। निन्दति। What is निन्दति? निन्दति। कं निन्दति?
निन्दति निन्दति Okay. बालकान् निन्दति हाँ, एकवचने बालकं निन्दति। बालकं निन्दति कम् इति एकवचने अस्ति किल? हाँ, कं कः बालकं महोदय कः निन्दति as उत्तुस्ते meaning निन्दति ब्लेम् Horse. हाँ स्कोल्ड blame हाँ scold हाँ Scold is tarjayati, right? that's both Okay. हाँ Nindati. Criticize, right? Criticize. like condones आम् condemn आम् Condemn, it says. Okay. हाँ Nindati is अम्बा also अम्बा कां निन्दति? Ambaha putriam nindati. द्वितीया भक्ति पुत्री इत्यस्य न बालिकां Putrim. बालिकां निन्दति अस्तु पुत्री इत्यस्ति चेत् Putrim. हाँ पुत्र्यां पुत्रीं पुत्रीं Putrim. पुत्रीं हाँ द्वितीया विभक्तिः पुत्रीं Putrim. हाँ, तर्हि सम्पूर्णवाक्यं अम्बा पुत्रीं निन्दति पुत्रीं निन्दति। अम्बा किं निन्दति? Alika did not Kim- behave Putram nindati. न पुत्रः इति पुल्लिङ्गशब्दः किं निन्दति नपुंसकलिङ्गम् I was going to say, I'm thinking like if you say Kim, it applies to anybody, right? न न न तत्र लिङ्गं द्रष्टव्यं Oh, okay. हाँ So, किं निन्दति? Kim. किमपि वस्तु Oh, kimapi vastu, okay. नपुंसकलिङ्गं निन्दति नपुंसक Churikam nindati. हाँ तत् चूरि? भवितुम् आम् चुरिकाम् आम् यद्यपि स्त्रीलिङ्गशब्दः तथापि तत्र वस्तु भवति अतः यथा गोविन्दमहोदय उक्तवान् यदा लिङ्गं न ज्ञायते Oh, वस्तुनः लिङ्गं यदा न ज्ञायते तदा तत् अथवा नपुंसकलिङ्गशब्दं वक्तुं शक्यते अतः अम्बा किं निन्दति इत्युक्ते अम्बा दूरवाणीं निन्दति द्वारं निन्दति वाहनं निन्दति वृक्षं निन्दति एवं why vuksham condones nindati is तथैव correct तथैव तथैव I mean, Just for वाहनं the- अम्बा वाहनं निन्दति वाहनं doesn't नपुंसकलिङ्गे अस्ति we निन्दति अम्बा निन्दति आम् or tire puncture अम्बा निन्दति अम्बा वाहनं निन्दति सत्यम् अम्बा किमर्थं निन्दति किमर्थम् अम्बा किमर्थं she is upset आम् अम्बा रोषेण रोषेण निन्दति कोपनिवारणार्थं निन्दति कोपनिवारणार्थम् उत्तमं कोपनिवारणार्थं निवारणार्थं निन्दति अस्तु बालकः कुत्र धावति बालकः विद्यालयं धावति बालकः dhavati is running right आम् बालिका किं नयति बालिका चषकं बालिका पुष्पं नयति पुष्पं पुष्पं नयति चषकं नयति द्वयमपि सम्यक् किं कुत्र कति कदा कथं बालिका अहं चिन्तयामि कथं प्रष्टव्यमिति कति कदा किं कुत्र कति कदा किमर्थं किमर्थं बालिका कुतः नयति कुतः नयति नयति बालिका उद्यानतः नयति किं पुष्पं नयति बालिका गृहतः नयति गृहतः नयति कुतः इति जानन्ति किल that means where
फ्रॉम वेयर From where? कुतः हाँ गृहतः पुष्पं नयति। आम् अवगतं वा तत्र सप्तककाराः ज्ञाताः वा किं कुत्र कति कदा किमर्थं कुतः कुतः किं कथं किमर्थं कुतः हाँ, कथं किमर्थं कथं कुतः कथं किमर्थं किं कुत्र कति कदा कुतः कथं किमर्थम् कुतः कथं किं कुत्र तर्हि अत्र विभक्त्याः अभ्यासः जातः अनन्तरं किम् उक्तवान् गोविन्दमहोदय तत्र अष्टमपाठपर्यन्तं पश्यन्तु इति सप्तमपाठः तु द्वितीयविभक्त्याः तदा पाठः तत्र अष्टम अध्यायं तत्र हा अस्तु कुत्र अहं शब्दं वदामि भवन्तः द्वितीयाविभक्तिं वदन्तु अथवा सा Ta. तान् Tam. ताम् Tam. let me write it down सा ताम् आम् अत्र कोष्टके अस्ति महोदय 7.2 7.2 कोष्टके अस्ति परन्तु अधुना अदृष्ट्वा कुर्मः एकनिमेषं यावत् ओके इच्छन्ति चेत् पश्यतु इच्छन्ति चेत् एकवारं पश्यतु अनन्तरम् अहं परीक्षारूपेण करोमि ओके सो सा तान् ताम् ताम् आम् then पृच्छामि वा ता पृच्छतु सः तं ताम् so his her tam means सः her सः न सः पुल्लिङ्गे अस्ति तस्य द्वितीया विभक्तिः तं द्वितीया द्वितीया विभक्तिः आम् ताम् तर्हि अस्तु एषः and tam is Etam. एतम् Etam. Etam. आम् एषः एतम् इति भवति एषा Esha. Etam. एषां tam आम् सः Tam. तं उत्तमम् तत् तं Tam. तत् इत्येव Tat. तत् इत्येव आम् एतत् एतत् Etat. एतत् आम् एतत् एतत् इत्येव भवान् भवन्तं Bhavantam. आम् भवती Bhavatim. भवतीं भवन्तं भवतीम् अहम् Aham. माम् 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 I'm looking at the Aham. book that's cheating. Mom. Could you explain? So saha pullinge, tam is him. Yes. सः इस् द द्वितीया विभक्ति तम् इस् द्वितीया विभक्ति ऑफ सः इट इज आल्सो पुल्लिंग Oh, so Ram, Ramah, Ramam. रामम् So like आम् that, saha tam आम् and sa tam. आम् स्त्रीलिङ्गे सा ताम् Okay. एषा Esha etam, आम् esha etam. एषः एतम् एषा एतम् आम् Kam, सा kam. का काम् कः कम् Saha kam. आम् Saha kam means kam. what? Which kam. one? व्हाट वाज द क्वेश्चन Saha kam is that saha means that him. Kam. No, it doesn't translate into English like that. अत्र वाक्ये यदा वदन्ति तदा कर्मपदमस्ति चेत् द्वितीया विभक्तिः भवति कर्तृपदमस्ति चेत् प्रथमा भवति Can you give an example of आम् bhavan, bhavantam? हा भवान् अस्ति अहं भवन्तं पश्यामि Bhavan asti. आम् Bhavan is there. हा And bhavantam
अहं भवन्तं पश्यामि. Pashami is seeing. I see you. अहं भवन्तं पश्यामि. Oh, भवान् अस्ति, you are there. I see you. अहं भवन्तं पश्यामि. oh. द्वितीया विभक्ति. द्वितीया विभक्ति. आम्. अस्मिन् विषये प्रश्नः नदी इति. द्वितीया विभक्ति. Nadyam, नदीं. न नदीं. Nadim. Aham nadim Like pashyami. Bhavatim, Nadim. आम् तथैव. नद्याम् इति रूपं किं? कस्य रूपं षष्ठी नद्यां? विभक्ति. षष्ठी विभक्ति. Nadyam No, सप्तमी, no, षष्ठी विभक्ति. सप्तमी. saptami. सप्तमी विभक्ति. Saptami. आम्. यथा Nadyam means in the river. आम्. यथा Nadim, रमायां मायां. Nadim. मालायां सप्तमी विभक्तिः. So Nadim is rivers. सप्तमी विभक्ति. हाँ. नदी Nadim, रिवर. Nadim, Dvitiya. द्वितीया विभक्ति. आम्. So Nadi. नाट् द्विवचन. द्वितीया विभक्ति. Yeah. Yeah. Vivachana plural, but Dvitiya. आमाम्. His object. आम्. Nadi. ऑब्जेक्ट. करेक्ट. तर्हि Aham द्वितीया khadami. विभक्तिः अवगता वा? Mam. द्वितीया विभक्तिविषये. Aham khadami. Aham khadami means I'm eating. आम्. Then mam khada. No, no. अहं भोजनं खादामि. अहं फलं खादामि. फलं द्वितीया विभक्ति. अहं फलं And खादामि. mam means we. No. Mm. Mam means I. Mind. No, no. not even mine. So Mine. it doesn't translate into English. The mom. Okay. अत्र यदा ऑब्जेक्ट भवति तदा माम् इति वदामः. मां पश्यतु. Look at me. मां पश्यतु. एवं. Mhm. Mam pashyati. द्वितीया विभक्तिः विषये प्रश्नः अस्ति वा? अन्य प्रश्नः? वृक्षः कथं भवति? वृक्षं. आम्. Vruksham. वृक्षं. ग्रामः. रामं. Ramam. Ramam. आम्. अपि च अहं. मां. Vayam. Mam. माम्. आम्. कः? कं. Kam. का? कां. Kam. उत्तमम्. अद्यतन. अद्यतनः. Mm. Adyatanah. Vargasya. अद्यतनम्. उत्तमम्. अद्यतन. अद्यतनम्. Oh. Adyatanam. Mhm. आम्. Adyatanah means today. आम्. Today's. today's news. अद्यतनवार्ताः. So today's उपयोगं varta. वाक्ये उपयोगं करोतु महोदय. हा. अद्यतनं. हा. तत्र वार्ता इति शब्दम् उपयुज्य वदामि, यतोहि स्त्रीलिङ्गे अस्ति. तदा अद्यतनी इति भवति. अद्यतनी इत्यस्य द्वितीया विभक्तिः कथं भवति? Adyatanim. आम्. तर्हि अद्यतनीं वार्ताम् अहं पश्यामि. ओके. अद्यतनीं वार्ताम् अहं शृणोमि. हा. अद्यतनीं वार्ताम्. Adyatanim. अद्यतनीं. Aham shrunomi. Mam shrunomi. न. Mam shrunoti. तत्र Mom is सः मां पश्यति. सः मां पश्यति. So आम्. he sees me. He's seeing me. आम्. मां पश्यति. सः मां पश्यति. I'm object, so मां. Object is मां. Other subject is aham.
अत्र आङ्ग्लभाषायां we say listen to me, परन्तु तत्र संस्कृतभाषायां मां शृणोतु इति प्रयोगः नास्ति इति मन्ये. Oh. It doesn't translate exactly. अहं वदामि भवान् शृणोतु एवम्, अथवा यद् अहं वदामि तत् शृणोतु एवं भवति. यत् अहं वदामि यत् what I say, यत् तत् पाठः अस्ति किल अन्ते, यत् अहं वदामि तत् शृणोतु. तत् शृणोतु. What I say, that you listen. एवं. What and that. अहम् I. अस्तु तर्हि Bhavati means Bhavati, his, hers. not hers. It's again don't translate this one into English. Okay, Dvitiya does not I'm translate trying into to English. understand. परन्तु object इति चिन्तयतु. She goes versus I see her. Right? She in the first one is the subject. अतः भवती अथवा not she, you go, but assume it's a female because bhavan and bhavati means you. So bhavati gacchati, meaning you, mahila, some mahila goes, you go. Parantu I see you. In that phrase, you is the object. I am the subject, right? I see you. In that sentence, I am the subject, you are the object. So what do I see? I see you. You are the object there. So when you're the object, you become dvitiya. So aham bhavatim pashyami. Bhavatim is the object. With the other vibhaktis, it is easier to translate into English, but this one, Dvitiya Vibhakti is difficult to do that. It translates better into some regional languages. So yeah, you might find that easier. Okay. Keep practicing for me. अस्तु अग्रे पृष्ठतः पुरतः इति अस्ति पाठः. तत्र षष्ठीविभक्तिः उपयुज्यते. षष्ठीविभक्तिम् एकवारं पश्यामः. रामः षष्ठीविभक्तिः का? रामस्य. आम्. नदी षष्ठीविभक्तिः का? नद्यायां. न. नद्यां. नद्यायां. नद्यायाः. षष्ठीविभक्ति. नद्याः. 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 आम्. तत्र नदी इत्यस्य प्रथमा विभक्तिः बहुवचनं कथमस्ति? नदीः. न. नद्यः. नद्यः. So they're very similar. प्रथमा विभक्ति बहुवचनम and षष्ठी विभक्ति एकवचनम. This is नद्यः. प्रथमा विभक्ति बहुवचनम. षष्ठी विभक्ति एकवचनम is नद्याः. नद्यः नद्याः. परन्तु अर्थः भिन्नः अस्ति. अस्तु वा? तर्हि पुनः वृक्षः. बहुवचनं षष्ठी विभक्ति किं? नदीनां. तर्हि वृक्षः षष्ठी विभक्तौ. वृक्षस्य. आम्. No, what am I saying? I'm still in Dvitiya Vibhakti. षष्ठी विभक्ति वृक्षं वृक्षस्य. आम्. माला. मालायाः. विभक्ति भगिनी. षष्ठी विभक्ति. आम्. तर्हि दूरवाणी. दूरवाण्याः. आम्. दूरवाण्याः. अनन्तरं लेखनी. लेखन्याः. पुष्पाधानी.
पुष्पाधान्याः पुष्पाधान्याः फलं फलं आ, फलस्य फलस्य आम् द्वारं द्वारस्य द्वारस्य वाहनं वाहनस्य तत्र पुरतः पृष्ठतः वामतः दक्षिणतः अपि च उपरि अधः एतानि उपयुज्य वाक्यानि वदन्तु षष्ठीविभक्तिम् उपयुज्य वाक्यानि वदन्तु वृक्षस्य उपरि फलम् अस्ति उत्तमम् मम आ, न- पृष्ठतः मम मम पृष्ठतः चित्रं भवति आम् अस्ति अस्ति आम् स्वतन्त्र महोदय हम्म, मम पुरतः no, मम पुरतः wall, what do you call wall? भित्तिः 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 अस्ति अस्तु आम् पृष्ठतः right मम पुरतः पुरतः is back, right? सङ्गणकम् अस्ति Oh, that's पुरतः पृष्ठतः is back. oh, so मम पुरतः सङ्गणकम् अस्ति आम् सङ्गणकम् अस्ति मम पृष्ठतः नद्याः अस्ति। मीनाः अस्ति सन्ति नद्याः तत्र किं वक्तुम् इच्छति मीनाः सन्ति नद्यां मीनाः सन्ति अथवा नद्याः मीनाः सन्ति नद्यां हाँ, मीनाः सन्ति आम्। नद्याः मम दक्षिणतः विद्युत् दीपं विद्युत् अस्ति लैट् लैम्प् विद्युद्दीपः विद्युत् अस्ति दीपम् अस्ति और दीपः अस्ति दीपः Oh, पुल्लिङ्ग् really? शब्दः आम् पुस्तके अस्ति तत्र So chapter 4 asti for asti it is prathama vibhakti vidyut deepah asti विद्युद्दीपः अस्ति आम् प्रथमा not विभक्ति tritiya vibhakti na नाट् द्वितीया विभक्ति नो oh यतोहि मम पृष्ठतः विद्युद्दीपः इति कर्तृपदमस्ति कः अस्ति विद्युद्दीपः अस्ति किल Oh. अतः कर्तृपदमस्ति सब्जेक्ट् इस् आल्वेस् प्रथमा विभक्ति okay नद्याः जलं कलुषितः अस्ति कलुषितम् अस्ति कलुषितम् अस्ति यतोहि जलं नपुंसकलिङ्गे अस्ति अतः कलुषितम् अपि नपुंसकलिङ्गे नद्याः जलं कलुषितम् अस्ति उत्तमम् लेसन् विद्युद्दीपः कुत्रचित् अहं दृष्टवान् 1.3 तत्र अस्ति शब्दः विद्युद्दीपः yeah vidyut deepah asti 1.3 oh my god vidyut deepah 1 point that's where I learned the word vidyut deepah आम् but yeah it is actually prathama vibhakti आम् दीपः तर्हि उपरि अधः इति उपयुज्य वाक्यानि वदन्तु one I could not hear say it again उपरि अधः up अप् एण्ड् डौन् मम उपरि आकाशमस्ति आकाशः मम अधः अधः कार्पेट् अस्ति हरिदीपः अधः मार्जालम् अस्ति मार्जालः अस्ति आम् oh that's a very important point oh my gosh shakatah devalayah vrikshah asti Marchalaya is a cat, a dog. cat no आम् केट्
अवगतं वा तत्र? गृहे उपरि पक्षिः अस्ति। गृहस्य उपरि वा? गृहस्य आम्। गृहस्य उपरि हा, पक्षिः अस्ति। पक्षी अस्ति, दीर्घं पक्षी अस्ति। पक्षी अस्ति। आम्। So, एतानि एतेषां वाक्यानां I don't know. सप्तमी विभक्ति किं महोदय? एतेषु वाक्येषु केशवस्य पुरतः शकटः अस्ति, तस्य पृष्ठतः वसतिमन्दिरमस्ति। प्रति वाक्ये I mean there is Shashti Vibhakti, there is Panchami Vibhakti, there is Prathama Vibhakti. आम्। केशवस्य पुरतः शकटः अस्ति. Okay, so शकटः अस्ति is the main षष्ठी sentence. विभक्ति विभक्ति एव षष्ठी विभक्ति एव अस्ति। तदेव अस्ति। आम्। तस्य पुरतः is देवालयस्य शकटस्य Purata is in front of you, Pushrata is what back do you of you. call it? अव्ययम्। अव्ययम्, yeah. Oh gosh, yeah, अव्ययानि. पुरतः, पृष्ठतः, दक्षिणतः, वामतः, उपरि. तस्य तेषां शब्दानां सप्तमी विभक्तिमपि वदामः एकवारं। स्ववृक्षः, वृक्षे आम्, फलं, Vrikshasya. Oh, फले, फले, नदी, नद्यां yeah. आम्, जानकी, जानक्यां Anikyaha. जानक्यां सप्तमी विभक्ति, Janakyam. Oh, okay. माला, मालायां रमा, रमा, Ramyam. रमायां आम्, रमा इत्युक्ते लक्ष्मीः। रमायां रामः, रामे आम्, कः? हे Actually, I don't know if we've learned that. It kasmin iti bhavati. कस्मिन् कस्मिन् Kasmin. Yeah, so we haven't learned the saptami for the sarvanama pada. Astu. Tarhi 8.1 तः समापितवन्तः। वाक्यं वाक्ये, right? वाक्यं वाक्ये, आम्, नपुंसकलिङ्गशब्दः। अन्यः कोऽपि प्रश्नः अस्ति वा? एकः प्रश्नः नवनीत महोदय, आम्, कृदन्तरूपाणि इति उक्ते किं? तत्र दृष्टं वा अभ्यासपुस्तके? No, it's another book. तत्र इट्स् अ कृत् इति सफिक्स् अस्ति, प्रत्ययः अस्ति. So a lot of different verbal forms use those krit suffixes. Is it antonym? No, not antonym. यथवा अत्र अस्मिन्नेव पुस्तके त्वा अपि च तुमुन् इति पठितवन्तः किल? गन्तुं, गत्वा, त्वा अपि च तुमुन् अस्ति किल? ते प्रत्ययाः, सफिक्सेस् सन्ति। वयं मूलशब्दं स्वीकृत्य तस्य उपरि प्रत्ययान् योजयामः. We join suffixes to that. So गम् धातोः उपरि तुमुन् योजयामः, तदा गन्तुम् इति शब्दः उत्पद्यते। गम् धातोः उपरि त्वा प्रत्ययं योजयामः, तदा गत्वा इति शब्दः उत्पद्यते। तथैव एते सर्वे तुमुन्, त्वा, एते सर्वे कृत् प्रत्ययाः इति उच्यन्ते।
Tatra, that's the name given to these. Krit pratyaya. There are other categories of pratyayas, but these are known as Krit If pratyayas. you say patita, apatit, what is it? Is it antonym? No. Which Uh, one? Prefix is Abhyasa Darshini. pratyaya Uh, and Gatavan, prefix. Patitavan ityadini bhutakrudantarupani. यतोहि तत्र Pathat, तवतु agachat, avadat. Iti yukte artham. So भूतकृदन्तरूपाणि सन्ति तत्र पठितवान् गतवान् क्रीडितवान् यतोहि तत्र प्रत्ययः अस्ति प्रत्ययः अत्र तवतु इति प्रत्ययः अस्ति तत्र there is a suffix at the end of that tavatu. When you add tavatu to the root word you get gatavan or patitavan, words like that. वयं पठितवन्तः गोविन्दमहोदय पाठितवान् यदा वयं 11.1 and 11.2 section 11.2 कृतवन्तः तदा महोदय पाठितवान् that त्वप्रत्ययरूपाणि भूतकालस्य तवतु प्रत्यय Tavatu. Okay. Got it. But patat, apatat, is it antonym or no? It's not antonym. Apatat is bhutakale eva. It also means Bhutakale. Bhutakale. Apatat, What does it mean? Patitavan, Samanam. Apatat and Patitavan. Patitavan. Same meaning. I was thinking it was antonym. No. Okay. Patitavan and apatat. Patitavan, apatat, both same. Same meaning, yes. Atra apatat iti krudantah nasti. Krudantam nasti. There is a different suffix that's used to make the apatat form. A prefix. A prefix. Prefix is a. Prefix is a, yes. Okay. अन्य प्रश्नः? कदा अस्ति भवतां परीक्षा जानन्ति वा? पञ्जीकरणं न कृतवन्तः? I looked at registration. I saw the site. There is so many other things. No P1, no S2S. I didn't see. Okay. Maybe we can request Govind Mahodaya to I asked send us a last link. week. He said mid-June. Oh, okay. He would tell us something like that. But and the exam is on the Zoom. I don't know. August. Exam is on Zoom. Zoom. August मासेरा अस्तु वा August मासे परीक्षा. अहमपि न जानामि. अस्तु तर्हि. I hope he tells us. Yeah, June मासे प्रायः लिङ्क् आगच्छति. But June मासे गोविन्द महोदय Bali Island, Bali Dvipam गमिष्यति. आमाम्. So I hope he doesn't forget. Yeah. He won't forget. धन्यवाद महोदय. Yeah. Shivaratri. शिवरात्रि. For अस्तु me समापयामः. it's almost 10:20. आमाम्. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्ति. हरि ओम. धन्यवादः.
धन्यवाद। धन्यवाद महोदय, पुनर्मिलामः।